వెల్కమ్ టు పుష్ప రంగోలి ఆర్ట్ లక్ష్మీ చతుర్వింశతి నామాలు శ్లోక రూపంలో ॐ नमः श्रियै लोकदात्र्यै ब्रह्ममात्रै नमो नमः नमस्ते पद्मनेत्राय पद्ममुख्यै नमो नमः प्रसन्नमुखपद्माय पद्मकान्त्यै नमो नमः नमो बिल्ववनस्ताय विष्णुपत्न्यै नमो नमः विचित्रक्षौमधारित्र्यै मृदुश्रोण्यै नमो नमः पक्व बिल्वफलापीना तुङ्गस्तन्यै नमो नमः सुरक्तपद्मपत्राभाकरपादतले शुभे सुरत्नाङ्गदकेयूरा काचीनूपुरसोभिते यक्षकर्दमसंलिप्ता सर्वाङ्गे कटकोज्झले माङ्गल्याभरणैश्चित्रैः मुग्धाहारैर्विभूषिते ताटङ्कैरवतंसैश्चा शोभमानमुखाम्बुजे पद्महस्ते नमस्तुभ्यं प्रसीदा हरिवल्लभे मुग्यजुस्सामरूपायै विद्यायिते नमो नमः प्रसीदास्मान् कृपा दृष्टि पातैरालोकयाब्धिशे ये दृष्टास्ते त्वया ब्रह्मा रुद्रेन्द्रत्वं समाप्नुयुः लक्ष्मीचतुर्विंशति इरवै नामालो श्री श्रीलोकधात्रय नमः ब्रह्ममात्रे नमः श्रीपद्मनेत्राय नमः श्रीपद्ममुख्यै नमः श्रीप्रसन्नमुखपद्माय नमः श्रीपद्मकान्त्यै नमः श्री िल्ववनस्ताय नमः श्रीविष्णुपत्न्यै नमः श्रीविचित्रक्षोमधारिण्यै नमः श्रीमृदुश्रोण्यै नमः श्रीपक्वबिल्वफलापीना तुङ्गस्तन्यै नमः श्री सुरक्तपद्मपत्राभा करपादतला करपादतलाय नमः श्रीशुभाय नमः श्री सुरत्नाङ्गदकेयूर काञ्चीनूपुरशोभिताय नमः श्री यक्षकर्दमसंलिप्ता सर्वङ्गाय नमः श्रीकटकोज्जलाय नमः श्रीमाङ्गळ्याभरणैश्चित्रै मुक्ताहारैर्विभूषिताय नमः श्रीताटङ्कैरवस

locus mentioned in description.